नटेशभुजङ्गस्तोत्रं लोकानाहूय सर्वान् डमरुकनिनधैर्घोरसंसारमग्नान् दत्वा भीतिं दयालुः प्रणतभयहरं कुञ्चितं वामपादम् उद्यत्येदं विमुक्तेरयनामिति कराद्दर्शयन् प्रत्ययार्थं विप्रदह्निं सभायां कलयति नटनं यः स पायान्नटेशः दिगीशादिबन्धं गिरीशानचापं मुरारातिबाणं पुरात्रासहासं करीन्द्रादिचर्माम्बरं वेदवेद्यं महेशं सबेशं भजेऽहं नटेशं समस्तेश्च भूतैः सदा नम्यपाद्यं समैस्तकबन्धुं मनोदूरमेकम् अपस्मारनिघ्नं परं निर्विकारं महेशं सबेशं भजेऽहं नटेशं दयालुं वरेण्यं रमानाथवन्दं महानन्दभूतं सदानन्दनृत्तं सभामध्यवासं चिदाकाशरूपं महेशं सबेशं भजेऽहं नटेशं सभानाथमाद्यं निशानाथभूषं शिवावामभागं पदाम्बोजलास्यं कृपापाङ्गवीक्षं युमापाङ्गदृश्यं महेशं सबेशं भजेऽहं नटेशं दिवानाथरात्रि शवैश्वानराक्षं प्रजानाथपूज्यं सदानन्दनृत्तं चितानन्दगात्रं परानन्दसौगं महेशं सबेशं भजेऽहं नटेशं करे काहलीकं पदे मौक्तिकालीं गले कालकूटं तले सर्वमन्त्रं मुखे मन्दहासं भुजे नागराजं महेशं सबेशं भजेऽहं नटेशं त्वदन्यशरणं न पश्यामि शम्भो मदन्यः प्रपन्नोऽस्ति किं तेति दीनः मदर्थे ह्युपेक्षा तवासीत् किमर्थं महेशं सबेशं भजेऽहं नटेशं भवत्पादयुग्यं करेणावलम्बे सदा नृत्तकारीन् सभामध्यदेशे सदा भावये त्वां तथा दास्यसीष्टं महेशं सबेशं भजेऽहं नटेशं भूयः स्वामिन् जनिर्मे मरणमपि तथा मास्तु भूयः सुराणां साम्राज्यं तच्च तावत् सुकल्लवरहितं दुःखदं नार्तये त्वां सन्तापद्नं पुरारे दुरि च तव सभामन्दिरे सर्वदा त्वन्नृत्तं पश्यन् वसेयं प्रमथगणवरैः साकमेताद्विदेहि।